व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं पञ्चमाध्यायस्य प्रथमपादस्य द्वितीयाह्निकस्य तस्य अभावस्ततलो इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने विचारः सञ्जातः यत् तथा कश्चिन् स्पृशन्नेव छिन्नति कश्चित् लम्बमानोऽपि न छिन्नति यत्कृता विशेषः तद्द्रव्यम्। अर्थात् कश्चित् एवं भूतः तत्र स्पृशन्नेव छिन्नति स्पर्शन् तत्र स्पर्शं कुर्वन्नेव छिन्नति यथा खड्गादि एवं भूतं द्रव्यं वर्तते स्पृशन्नेव छिन्नति। कश्चित् लम्बमानोऽपि न छिन्नति यथा कार्पासादि लम्बमानोऽपि न छिन्नति। तो एवं भूतं तत्र यत्कृतः विशेषः तद्द्रव्यं यत्कृतः विशेषः भवति तद्द्रव्यं भवति। तथा कश्चित् एकेनैव प्रहारेण व्यवर्गं करोति एकेनैव यथा तत्र एवं भूतं खड्गादि यद् वर्तते एकेनैव प्रहारेण तत्र व्यवर्गम् अर्थात् विभागं करोति। कश्चित् द्वाभ्यामपि न करोति। कश्चित् एवं भूतः द्वाभ्यां तत्र यदा तत्र दण्डः भवति अथवा दण्डं नाम तत्र कर्पाशयो भवति तत्र द्वाभ्यां प्रहाराभ्यामपि न तत्र व्यवर्गं करोति। यत्कृतः विशेषः तद्द्रव्यं भवति इति द्रव्यविषये चिन्तनं जातम्। तद्विषये विचारोऽपि कैयटेन अथ च नागेशभट्टेन अत्र विचारो विहितः। तत्र नागेशभट्टः भाष्ये तद्द्रव्यं यत् युक्तं वर्तते यत् वृतो विशेषः तद्द्रव्यम् इति प्रतीकमादाय भाष्यस्य व्याख्यानं करोति। वदन्ति इति तत्र रूपेण तत् अत्र वदन्ति एवं हि रूपादि समवायि कारणतैव द्रव्य सिद्धौ एतत्पर्यन्तं धावन वैफल्यापत्ति। रूपादि समवायि कारणतया रूपादि अर्थात् रूप रसगंध समवायि कारणतया यत्र भवति तद्द्रव्यम् इति वक्तुं शक्यते। तो अतिरिक्तस्य गुरुत्वाश्रयस्य अभावेपि दशगुंजाभिः अल्पगुंजाभ्यः अधिकाभ्यः नामोन्नामोऽनेक गुरुत्वैरेव दृष्टः। अर्थात् अतिरिक्तस्य गुरुत्वाश्रयस्य अभावेपि तत्र द्रव्यं भवति। यथा तत्र दशगुंजाभिः अल्पगुंजाभ्यः अधिकाभ्यश्च यतोहि गुंजा इति प्रमाणमपि वर्तते। गुंजा यस्य परिमाणं माप्यते तत्र गुंजा शब्दोऽपि परिमाणवाचकः भवति। अतएव अत्र दशगुंजाभिः अल्पगुंजाभ्यः अधिकाभ्यः तो नामोन्नामोऽनेक गुरुत्वैरेव दृष्टः तद्वत् तत्रापि तैरेव द्रव्यानतिरिक्तैः तदुपत्तौ तदरिक्त द्रव्य सिद्धौ इदं मानम्। अर्थात भिन्नतयापि द्रव्य सिद्धिर्भवति एकेनैव रूपेण द्रव्य सिद्धि स्यात् एवं तु नास्ति। अतएव अत्र उच्यते तद्वत् अत्रापि तैरेव द्रव्यानतिरिक्तैः तदुपपत्तौ न तदरिक्त द्रव्य सिद्धौ इदं मानं वर्तते। किंचैवं पटादौ सूत्रादिभ्यः अधिक गुरुत्वात् उपलम्भापत्तिः भवति।
तस्मात् यत्कृत्यो विशेष इति भाष्यस्य कार्पाशः तदधि गुरुत्व समूह कृतः विशेषः पटे वर्तते। तत्समूहः द्रव्यम् अर्थात् तत्र तंतु समूहः पटनामकं द्रव्यं भवति। एवञ्च तुल्यन्यायात् रूपादि समूहः एव द्रव्यम् इति वक्तुं शक्यते। प्रत्येकं च गुणत्वम् इति द्रव्यगुणयोर्भेद विसिद्धौ प्रकृति प्रत्ययार्थयो भेदोपपत्तिः इत्यपि तत्र समादीयते। किंच तेषामेव प्रत्येकं द्रव्यत्वे अनेक द्रव्य प्रतीत्यापत्तिः इत्यपि वर्तते। तद्विषये उच्यते एवञ्च अयुत सिद्ध रूपादि परमाणु रूपावयवानुगतः समूहः द्रव्यम्। अयुत सिद्ध तो अयुत सिद्ध रूपादि परमाणु रूपावयवानुगतः यह समूह तद्द्रव्यम्। अतः वनादेः न द्रव्यत्वम्। स्पष्टं च स्त्रियां सूत्रे भाष्ये उक्तं च द्रव्ये च भवतः कः संप्रत्ययः गुण समुदाय द्रव्य इत्युक्तं वर्तते। तथा तपर सूत्रे भी भाष्ये कथितं वर्तते कं च प्रत्यावयवो गुणः समुदायम् इति दिक् एवं रूपेण स्वमत्या अत्र द्रव्य विषये नागेश भट्टेन प्रतिपादितम्। अग्रे तावत् भाष्यकारः द्रव्यस्य भिन्नं लक्षणं प्रस्तौति अथवा यस्य गुणान्तरेषु प्रादुर्भवत्सु तत्त्वं न विहन्यते तद्द्रव्यम्। तथा कश्चन एकः गुणः तत्र वर्तते, कश्चन अन्योपगुणः तत्र प्रादुर्भूतः, तेन गुणान्तरेषु प्रादुर्भवत्सु तत्त्वं न विहन्यते, तस्य तत्त्वं तत्र भिन्नं न भवति, तत्त्वं नष्टं न भवति, तद्द्रव्यम् उच्यते। किं पुनस्तत्त्वं? तत्त्वं किमस्ति तत्र? तद्भावः तत्त्वम्। कथमिति? तद् यथा आमलिकी फलं वर्तते, आमलिकादीनां फलानां रक्तादयः पीतादयश्च गुणाः प्रादुर्भवन्ति। यथा अपक्वावस्थायाम् आमलिकीनां तत्र तेषां तत्र हरितस्वरूपं भवति, पक्वे सति तत्र रक्तं रूपं भवति, पीतं वा रूपं भवति। आमलकीदीनां फलानां रक्तादयः पीतादयश्च गुणाः प्रादुर्भवन्ति। आमलकं बदरम् इत्येव भवति, आमलकं बदरं तदेव भवति, आमलकम् आमलकमेव भवति, भिन्नं न जायते। अत्रापि तत्त्वं न विहन्यते तद्द्रव्य इति प्रतीकमादाय अत्र कैयटः कथयति एका तत्त्वं नाम एकाकार बुद्धिनिमित्तत्वम् इत्यर्थः। यदि रूपाद्यालम्बनैव आमलकादि बुद्धि स्यात् तदा पूर्वरूपादि विनाशात् अपूर्वरूपादि प्रादुर्भावाच्च तदेव आमलकम् इति प्रत्यभिज्ञा प्रत्ययः न उत्पद्यते। अस्ति च भिन्नाकार विद्युत्पत्ति तस्मात् अस्ति रूपाश्रयः द्रव्यम्। एतच्च पाकज रूपाद्युत्पत्तौ ये द्रव्य विनाशं नेच्छन्ति तन्मतेन द्रव्यं प्रत्यभिज्ञाश्रयेण कथितं वर्तते। ये तु पाकज रूपाद्युत्पत्तौ पूर्वद्रव्य विनाशम अपूर्वद्रव्यारंभं च अप्युगच्छन्ति एवं भूता ये जनाः तेषां कृते तन्मतेन द्रव्य भेदेपि जातेः एकत्वात् जात प्रतिभिज्ञाश्रयेण तथा कथितं वर्तते। तो एवं मतद्वयं वर्तते। एकं मतं यद् वर्तते रूपादि परिवर्तनेपि दश द्रव्य परिवर्तनं न भवति, एकं मतं वर्तते रूपादि परिवर्तनेन द्रव्यस्यापि परिवर्तनं भवति इति मतद्वयं। तो येषाम् इत्थं मतं वर्तते यत् पूर्वरूपादि विनाशात् अपूर्वरूपादि प्रादुर्भाव तदेव आमलकम् इति प्रतिभिज्ञा प्रत्ययो नोत्पद्येत। अस्ति च भिन्नाकार बुद्ध्युत्पत्ति तस्मात् अस्ति रूपाश्रयः द्रव्य इति एकेषां मतम्। एतच्च पाकज रूपाद्युत् ये द्रव्य विनाशं नेच्छन्ति तन्मतेन द्रव्यं प्रतिभिज्ञाश्रयेण ज्ञायते। ये तु पाकज रूपाद्युत्पत्तौ पूर्वद्रव्य विनाशम् अपूर्वद्रव्यारम्भं च अप्युगच्छन्ति स्वीकुर्वन्ति तन्मतेन द्रव्य भेदेपि तत्र जातेः एकत्वात् जात प्रतिभिज्ञाश्रयेण उक्तम्। एकत्र व्यक्ति प्रत्यभिज्ञाश्रयेण कथितम्, एकत्र जाति प्रतिभिज्ञाश्रयेण कथितम्। जातेश्च आधारः द्रव्यं भवति
ततः जातिमन्तरेण प्रतिभिज्ञायाः अभावात् द्रव्यमन्तरेण जात्युपलम्भाभावात् द्रव्यस्य सद्भाव निश्चयः भवति एवं विचारितं वर्तते। अग्रे तावत् भाष्यकारः कथति अन्वर्थं खल्वपि निर्वचनं गुणसन्द्रावो द्रव्यमिति। अत्र द्रव्यस्य अन्वर्थलक्षणं द्रव्यं नाम गुणान् द्रवतीति द्रव्यम्। अत्र एवम् अन्वर्थं नाम अतएव गुणसन्द्रावः द्रव्यम् इत्युक्तं वर्तते। अन्वर्थमिति अर्थान्वितात् द्रव्यं द्रव्य विपदेशादेव रूपादि व्यतिरिक्तं द्रव्यं सिद्धम् इत्यर्थः कैयटः कथयति। गुणसन्द्रावः इत्यस्य तात्पर्यं सन्द्रूयते संगम्यते आश्रियते इति सन्द्रावः, अर्थात् तत्र येन आश्रयणं भवति या आश्रियते स तत्र सन्द्रावः। अत्र सामि यु द्रु दुवः इति सूत्रेण अत्र घञ् प्रत्ययः भवति। गुणानाम् आश्रयः द्रव्यम् इति तेन संजायते। अत्र नागेशः कहते समुदाय समूहस्य भेदकल्पनयैव चाश्रयत्व व्यवहारोऽपि इति भावः एवं च गुणसमूहः द्रव्यम् इति पतञ्जलि योग भाष्येऽपि एवं रूपेण प्रतिपादनं तेन विरोधः न भवति। अग्रे तावत् भाष्यकारः अत्र प्रतिपादयति यदि तर्हि षष्ठी सामर्थ्यात् गुणे प्रत्ययाः उत्पद्यन्ते किम इयता सूत्रेण। यदि षष्ठी सामर्थ्यात् तस्य भावः इत्यनेन षष्ठी सामर्थ्यात् गुणे प्रत्ययः गुणे अर्थे प्रत्ययाः उत्पद्यन्ते तर्हि एतत् सूत्रस्य का आवश्यकता। एतावद् वक्तव्यं षष्ठी समर्थात् गुणः इति अत्रस्य यस्य गुणस्य भावात् इत्यादिना गुरुणा सूत्रेण अत्र कथितं स्यात्। एतस्मिन् विषये अग्रे पुनः अत्र भाष्यकारः कथयति षष्ठी समर्थात् गुणः इति यति उच्यमाने द्विगुणारज्जुः त्रिगुणारज्जुः अत्रापि प्राप्नोति तदा उच्यते अत्र दोषः नास्ति। गुणशब्दः यतोहि बहुषु अर्थेषु वर्तते। गुणशब्दः अयं बहु अर्थः अस्तेव समेषु अवयवेषु। अत्र गुणशब्दस्य अवयवार्थेऽपि प्रयोगः भवति यथा द्विगुणारज्जुः त्रिगुणारज्जुः इति। एवं तत्र द्रव्यपदार्थको वर्तते द्रव्यार्थोऽपि गुणशब्दस्य वर्तते। गुणवान् अयं देशः इत्युच्यते यस्मिन् गावः सस्यानि च वर्तन्ते। एवं तत्र गुणवाचकोऽपि तत्र द्रव्यवाचकोऽपि गुणशब्दः वर्तते। अप्राधान्यार्थेऽपि वर्तते गुणशब्दः। अस्ति अप्राधान्ये वर्तते यथा यो यत्र अप्रधानं भवति स आह गुणभूता वयमत्र। अप्रधान विषयेऽपि एतस्य प्रयोगः भवति। आचारेऽपि भवति तद् यथा गुणवान् अयं ब्राह्मणः अर्थात् सम्यक् आचारं करोति इत्यर्थः। संस्कारेऽपि वर्तते तद् यथा संस्कारम् अन्नं गुणवत् इत्युच्यते। तो संस्कृतम् अन्नं गुणवत् उच्यते। यदन्नं संस्कृतं भवति तस्य गुणत्वम्। एवं गुणशब्दः अत्र बहु अर्थः कथितः वर्तते। तो यस्य गुणस्य गुणस्य अभावात् इत्यत्र न्यासे अतिप्रसंगः न भवति। शब्देन विशिष्टस्य गुणस्य शब्दविवृत्तिनिमित्तरूपस्य उपादानात्। तो अत्र गुणशब्दस्य बहुर्थात् गुणसमुदाय द्रव्योऽपि कथनेऽपि न कश्चन दोषः इति प्रतिपादितवान् भाष्यकारः न तत्र कैयटश्च। अग्रे तावत् पुनः अथवेत्यादिना उच्यते अथवा सर्वत्रैव अयं गुणशब्दः समेषु अवयवेषु वर्तते। सर्वेषु अवयवेषु वर्तते यथा द्विगुणम् अध्ययनं त्रिगुणम् अध्ययनम् इत्युच्यते। चर्चा गुणान् क्रम गुणाश्च अपेक्ष होति नहि संहिता गुणाश्च चर्चा गुणाश्च। अत्र चर्चा गुणान् क्रम गुणान् च अपेक्ष अयं प्रयोगः भवति। द्विगुणम् अध्ययनं त्रिगुणम् अध्ययनं संहिता गुणान् चर्चा गुणाश्च आदाय न भवति। यद्येवं गुणवद् अन्नम् अत्र गुणशब्दः नोत्पद्यते न हि अन्यसूपादेव गुणाः समाः भवन्ति। अतः अत्र गुणवद् द्रव्यं गुणवद् अन्नम् इत्यत्र प्रयोगः कथं स्यात्। यतोहि सूपादयः समाः गुणाः न भवन्ति कदाचित् विषमाः अपि भवन्ति। नावश्यं वर्षमतः परिमाणतः एव वा साम्यं भवति।
तो अत्र साम्य विषय चिंतनम उच्यते। वर्ष्मतः अत्र न अवश्यं वर्ष्मतः परिमाणतः एव साम्यं भवति, किन्तु तर्हि युक्तितोऽपि भवति। अत्र साम्य विषय चिन्तनमस्ति। अत्र केवलं सामान्येनैव तत्र परिणामतः वर्ष्मतः अत्र न भवति साम्यं, किन्तु युक्तितः अपि भवति। यतो हि युक्तितः भवति, तो यो हि मुद्ग पृष्ठे लवण प्रस्थम प्रक्षिपेन्नादो युक्तम स्यात्। तस्य युक्तितः तो यो हि मुद्ग प्रस्थे लवण प्रस्थम प्रक्षिपेत, मुद्ग प्रस्थे लवण प्रस्थम प्रक्षिपेत। मुद्ग प्रस्थम इत्यर्थः प्रस्थ परिमाणात्मकं मुद्गमन्नम, लवण प्रस्थम अर्थात प्रस्थ परिमाणात्मकं लवणम इति एतस्य अर्थः वर्तते। तो यो हि मुद्ग प्रस्थे लवण प्रस्थम प्रक्षेपेत नादः युक्तं स्यात् तर्हि युक्तिसंगतं न स्यात्। यदि तावद् अदेह अन्नं नादो अत्तव्यम्। किं तात्पर्यम्? अति भक्षयति तदन्नम इत्येवं व्युत्पत्तौ अपि युक्ततः साम्याभावे मुद्ग प्रस्थे लवण प्रस्थम दत्तम स्यात् तादृशम् अन्नम अन्नपदवाच्यमेव न स्यात् इत्यर्थः। अतएव यदि तावत् अदेह अन्नम नादः अत्तव्यं स्यात्, तो अथ अनिते यथानितेः अन्नम नादः जग्भा प्राण्यात्। अर्थात अत्र युक्तितः साम्य भावे अन्नमेव तन्न स्यात्, कुतः पुनः तस्य गुणवत्वम् इत्यर्थः। एवं रूपेण अत्र यदि तावत् अन्ने एतावत् अदेह अन्नं नादः अत्तव्यं स्यात् अथ अनितेरन्नं नादः जग्भः प्राण्यात् इति अत्र विचारितवान् भाष्यकारः। अत्र एतद् विषये अत्र एते कैयटादयः प्रतिपादितं पूर्वमेव अस्माभिः उक्तम्। अग्रे तावत् भाष्यकारः कथयति शुक्लादिषु तर्हि वर्त्यभावात् वृत्तिर्न प्राप्नोति। शुक्लादिषु तर्हि वर्त्यभावात्, वर्त्यभावात् इत्युक्ते तत्र वृत्त्य अभाव, वर्तनं वृत्तिः, वर्त्यभावात् वृत्तेरभावात्, वर्तनं वರ್ತः वृत्तिरित्यर्थः। तो वರ್ತः अस्मिन् अस्ति इति वर्ति प्रत्ययार्थः, वर्ति इत्यस्य वर्त्यभावात् प्रत्ययार्थाभावात्, प्रकृत्यर्थ व्यतिरिक्त प्रत्ययार्थाभावात् वर्त्यभावात् इत्यस्य तात्पर्यं वर्तते। वर्त्यभावात् इत्यस्य तात्पर्यं भवति अत्र प्रकृत्यर्थ व्यतिरिक्त प्रत्ययार्थाभावात् इति। एवं एतस्य अर्थः अत्र कथितः वर्तते। तो वर्त्यभावात् अर्थात प्रकृत्यर्थ व्यतिरिक्त प्रत्यार्थाभावात् अत्र वृत्तिर्न प्राप्नोति शुक्लत्वं कृष्ण शुक्लता अर्थात त्वतल प्रत्ययः न स्यात्। किं पुनः कारणं शुक्लादयः एव उदाह्रियन्ते न पुनः वृक्षादयो वृक्षत्वं वृक्षता इति उच्यते। अस्ति अत्र विशेषः। कः विशेषः वर्तते? उभयवचना हि एते द्रव्यं चाहुः गुणं च। अर्थात शुक्लादयः शब्दाः यदा तत्र मतु लुक् भवति तदा ते द्रव्यस्य वाचकाः भवन्ति। शुक्लः अस्ति अस्मिन् इति शुक्लवान् शुक्लश्च इति प्रयोगद्वयं भवति। तो एवं शुक्लः गुणः शुक्लं द्रव्यम् इति उभयवचना हि एते द्रव्यं चाहुः गुणं च। यतो द्रव्यवचना ततो वृत्तिर्भविष्यति, यदा गुणवचना तदा न भविष्यति इति तात्पर्यं वर्तते। अग्रे तावदस्ति इमेपि तर्हि उभयवचनाः, इमेपि तर्हि उभयवचनाः अर्थात् द्रव्यमपि कथयन्ति गुणमपि कथयन्ति। कथम्? आरभ्यते मतुपलोपः। अत्र मतुपलोपः आरभ्यते अर्थात् मतुप्रत्ययस्य अत्र लुक् भवति।
गुणवचनेभ्यः मतुपः लुग् भवति अर्थात गुणवाची यः शब्दः वर्तते तस्मात् विहितः यः मतु प्रत्ययः तस्य लुग् भवति इति प्रतिपादितमस्ति। अत्र विचारः भवति अत्र तेन अत्र उच्यते शुक्लादिषु एवं क्षम्यताम् अत्र इमेपि तर्हि उभयवचनाः कथम् आरभ्यते मतु लोपः गुणवचनेभ्यः मतुभः लुग् भवति यथा द्रव्यवचनाः तदा वृत्तिर्भवति यदा द्रव्यवचनाः न सन्ति तदा वृत्तिर्न भविष्यति एवं रूपेण अत्र प्रतिपादितम्। अग्रे तावत् भाष्यकारः अत्र पुनः प्रतिपादयति यत् डित्थादिषु तर्हि वर्त्यभावात् वृत्तिर्न प्राप्नोति। अत्र मुख्यः विचारः भवति यत्र तस्य तस्य अर्थस्य भावः कः स्यात्। गुणवाचकः शब्दाः तेषां भावः कः वर्तते, ये अत्र भिन्नाः शब्दाः सन्ति तत्र भावः कः वर्तते। तो गुणविषये अत्र कथितं वर्तते। अत्र यतो हि गुणवाचकाः ये शब्दाः ते द्रव्यमपि कथयन्ति अथ च तत्र गुणमपि कथयन्ति। यदा द्रव्यं कथयन्ति तत्र गुणः तत्र भावपदार्थः भवति, यदा च तत्र गुणं कथयन्ति तदा तस्य धर्मादिकं तत्र भवति भावपदार्थत्वेन। एवं डित्थ विषयत्र उच्यते डित्था तर्हि वर्त्यभावात् वृत्तिर्न प्राप्नोति। डित्थत्वं डित्थता डाम्भिट्टता डाम्भिट्टत्वम् अत्र वृत्ति कथं स्यात्। यतो हि डित्थादयः यदिच्छा शब्दाः सन्ति तेषाम् अर्थगतं न किञ्चित् प्रवृत्तिनिमित्तम् अपेक्षन्ते। पुरुषेच्छा वशेनैव एते प्रवृत्ताः भवन्ति तत्तद्विषये। अतः अत्र भावपदार्थस्य अनिश्चयात् अत्र वृत्तिः न प्राप्नोति। अर्थात् अत्र तस्य भावस्तदलो इति सूत्रेण त्वप्रत्ययस्य तल्प्रत्ययस्य विधानं कथमपि न भवितुमर्हति। एतद्विषये भाष्यकारः समाददाति अत्रापि कश्चित् प्राथमिककल्पितः डित्थः डाम्भिष्ट च यतो हि यदा सृष्टेः आरम्भः सञ्जातः तो तत्र 30 कल्पाः भवन्ति। तत्र प्रथमः यः कल्पः तस्मिन् कल्पे कश्चन डित्थः सञ्जातः डाम्भिष्टश्च सञ्जातः। तस्तेन ये अर्जिताः गुणाः आचाराः क्रियाः ते डित्थत्वेन डाम्भिट्टत्वेन तेषां ग्रहणं भवति। अतएव भाष्यकारः कथयति कश्चित् प्राथमिकः डित्थः डाम्भिष्ट च तेन कृतां क्रियां गुणां वा यः कश्चित् करोति स उच्यते डित्थत्वं डाम्भिट्टत्वम् एतत् एवं डित्थाः कुर्वन्ति एवं डाम्भिट्टाः कुर्वन्ति। अतः यत् तत्र ये डिम्भाः डित्थाः डाम्भिट्टाः ये यत् यत् कार्यं यां च क्रियां कृतवन्तः सन्ति तेषां ते सताः क्रियाः गुणाः
तत्र भाव पदार्थ तत्र भावत्वेन तेषां ग्रहणं भवति। एवं डित्थाः कुर्वन्ति डाम्भिट्टाः कुर्वन्ति यत् कुर्वन्ति तदेव भावपदात्वेन तस्य ग्रहणं भवति। यस्तर्हि प्राथमकल्पिकः डित्थः डाम्भिट्टः तस्य तत्र वृत्त्यभावात् वृत्तिर्न प्राप्नोति तदा उच्यते नैष दोषः। यथैव तस्य काथञ्चित् कः प्रयोगः एवं वृत्तिरपि भविष्यति। तत्र काथञ्चित् कः प्रयोगः इत्यस्य किं तात्पर्यं वर्तते। अर्थात् यतोहि तस्य अर्थस्य प्रसिद्धिर्नास्ति, तो अर्थस्य प्रसिद्धेरभावात् अत्र व्यवहारः कस्यचित् कृते डित्थ इति डाम्भिट्ट इति यः कृतः वर्तते तर्हि सः व्यवहारः कथं कृतः वर्तते। तो यतोहि डित्थादयः एते यदिच्छा शब्दः यथा पूर्वमेव उक्तं, तो तत्र विनयादिषु कथञ्चित् शब्दस्य पाठात् स्वार्थे अत्र ठक् प्रत्ययेन काथञ्चित् कः इति प्रयोगः कृतः वर्तते। कथञ्चित् भावः काथञ्चित् कः इति अत्र ठक् प्रत्ययः। तो अयं डित्थः शब्दस्वरूपम् अर्थे अध्यस्य। डित्थ इति शब्दस्वरूपं यस्मिन् अर्थे तस्य डित्थ शब्दस्य प्रयोगः सञ्जातः तत् तस्य आरोपः भवति। अध्यस्य अयं डित्थः इति संज्ञा संज्ञसंबन्धः क्रियते। ततः शब्दरूपा संगात् यथा डित्थ शब्दस्य अर्थे प्रयोगः तथैव शब्दस्वरूपे अर्थे अध्यस्ते प्रत्ययः इत्यर्थः। अन्ये तु उत्पत्ति प्रभृत्या विनाशात् कौमाराद्यवस्था भेद भिन्न द्रव्य समवायिनीं जातिम इच्छन्ति। तो यद दर्शनावस्थान्तरेपि स एव अयं डित्थः इति प्रतिविज्ञा प्रत्यय उत्पद्यते तस्मिन् अर्थे तत्र एवं तत्र यथैव कान्तिका तथैव अत्र कथयति कैयटः। तो एवं संज्ञा संज्ञ संबंधः क्रियते तथा शब्दस्वरूपस्य शब्दस्वरूपासंगात् यथा डित्थ शब्दस्य अर्थे प्रयोगः तथैव शब्दस्वरूपे अर्थे अध्यास्ते प्रत्ययः अर्थात् तस्मिन् अर्थे प्रत्ययस्य विधानं भवति। अन्ये तु उत्पत्ति प्रभृत्या विनाशात् कौमाराद्यस्था भेद भिन्न द्रव्य समवायिनीं जातिमिच्छन्ति। तत्र जातिमिच्छन्ति यतोहि बाल्यावस्थायाः यत् शरीरं पौगण्डावस्थायाः शरीरं एवमेव युवावस्थायां यत् शरीरं तत्र प्रौढावस्थायां यत् शरीरं वृद्धावस्थायां शरीरम् एवं तत्र बहूनि शरीराणि जातानि। अतः तत्र बहूनि तत्तशरीर शरीर व्यवहार भेदेन डित्थाः अपि बहवः सञ्जाताः। अरि तत्र डित्थत्व जातेः बोधः भवति। अत्र एवं अत्र शब्दस्य स्वरूप संगात् यथा डित्थ शब्दस्य अर्थे प्रयोगः तथैव शब्दस्वरूपे अर्थे अध्यास्ते प्रत्ययः। अन्ये तु उत्पत्ति प्रभृत्या विनाशात् कौमाराद्यवस्था भेद भिन्न द्रव्य समवायिनीं जातिम् इच्छन्ति। यद् दर्शनात् अवस्थान्तरेपि स एव अयं डित्थः इति प्रतिभिज्ञा भवति तस्याम् अर्थे अत्र प्रत्ययः भवति इति समाहितवान्। अतीव शोभना विचार अत्र वर्तते एतेषाम् आचार्याणाम्। अत्र यथा डित्थ शब्दस्य प्रयोगः तथैव वृत्तिरपि भवति इति यत् कथनं वर्तते तद्विषये अत्र उच्यते कैयटेन। अन्यथा शब्दात् निर्विकल्पका भावेन निर्धर्मितावच्छेदक शक्तिग्रह भावेन च प्रयोग एव न स्यात्। यदा अन्यथा शब्दात् निर्विकल्पिका भावेन शब्दात् तत्र निर्विकल्पिका भावेन निर्धर्मितावच्छेदक शक्तिग्रह संभवेन अत्र प्रयोगः एव न स्यात्। कथं जात्यतिरिक्त पदार्थे विशेषता प्रकारतयोः साविच्छिन्नः एव बोधः भवति। अत्र निर्वच्छिन्नस्य बोधः सत्त्वातर बोधः एव न स्यात्। अन्यतु एवं व्याख्याने
घटादिपद सादृश्यत्वात् अस्य कथंचित पद प्रयोगा सामंजस्यम अर्थात व्याख्याने घटादिपद सदृशत्वात् घटादि सादृश्यम वर्तते अस्य कथंचित प्रयोगा सामंजस्यम अथ कथंचित प्रयोग असामंजस्यम कथंचित प्रयोग भवति तेन अत्र असमंजस्यम न भवति अत्र समन्वयः जायते इत्यर्थः अतो व्यक्तेरेव प्रकारता विशेषताख्य विषयता द्वयेन प्रकारता विशेषता प्रकारताख्या विषयता विशेषताख्या विषयता प्रकारता विशेषताख्य विषयता द्वयेन भानम अत्र भवति शक्तिग्रह प्रयोगयोः उत्पत्तिः अपि जायते अर्थात् अनेन शब्देन अयर्थः बोधव्य इत्याकारकस्य प्रतीतेः तत्र ज्ञानं जायते अग्रे तावत् वार्तिककारः कथयति यद्वा सर्वे भावाः स्वेन भावेन भवन्ति सतेषां भावः तदभिधाने अत्र एतत् प्रतिपादनम् अतीव शोभनं वर्तते भाष्यकारः तत्र वार्तिककारः यथा कथयति यद्वा सर्वे भावाः स्वेन भावेन भवन्ति सर्वे भावाः सर्वे पदार्थाः या सर्वे भावाः स्वेन भावेन भवन्ति सतेषां भावः तदभिधाने एतस्य तात्पर्यं कय्यटः कथयति पूर्वत्र लक्षणे जाति गुण द्रव्य लक्षणार्थाभिधायिभ्यः गवादिभ्यः शब्दस्वरूप गुण सामान्यादिषु प्रत्ययः हेतु शब्दाभिधायिभ्यः पूर्वोक्तेषु अर्थेषु इति प्रत्ययार्थ भेदेपि प्रधान प्रत्यर्था भेद अपेक्षः अत्र वर्तते अतएव अत्र यद्वा सर्वे भावाः स्वेन भावेन भवन्ति अत्र ये तु तेषां भावः तदभिधाने सतेषां भावः तदभिधाने वर्तते एवं अत्र प्रतिपादयति इह तु शब्दाभिधायिभ्यः पूर्वोक्तेषु अर्थेषु प्रकृत्यर्थ भेदेपि गुण प्रधान अत्र एवं तो ये शब्दाभिधाभ्यः पूर्वोक्तेषु अर्थेषु प्रकृत्यर्थ भेदेपि प्रधान प्रत्यार्था भेदापेक्षा अत्र विकल्पः अत्र स्वीकृतः वर्तते एवं अत्र जायते शब्दाभिधायिभ्यः शब्दस्वरूप मात्र परेभ्यः तत्र शब्देभ्यः इति तत्र तात्पर्यम् इत्थमत्र अर्थः अत्र विचारितः वर्तते अत्रैव अग्रे भाष्यकारः अत्र कथयति किमेभिः त्रिभिः क्षम्यताम् किमेभिः त्रिभिः भावग्रहणे क्रियते अत्र भावत्रयस्य अर्थभेदं पृच्छति अत्र भवन्तीति भावः शब्दः भवतेश्चेति वाच्य प्रवृत्ति निमित्तस्य निवृत्तिरूपः अत्र त्रिभिः भावैः अत्र ग्रहणं कथं क्रियते त्रयः भावाः अत्र कथं भवन्ति अत्र उच्यते एकेन शब्देन एकेन शब्दः प्रतिनिर्दिश्यते एकेन भावेन शब्दः निर्दिश्यते द्वाभ्यां भावाभ्याम् अर्थः निर्दिश्यते यद्वा सर्वे शब्दाः स्वेन अर्थेन भवन्ति स तेषाम् अर्थः तदभिधाने वा त्वतलौ भवतः इति अत्र एतस्य व्याख्यानम् अत्र करणीयम् नैवम् अन्यत्र भवति न हि तेन रक्तं रागात् इत्यत्र शब्देन रक्ते प्रत्ययाः उत्पद्यन्ते एवं नास्ति स्वतः कार्यो न भवति शब्दे असमर्थात् अर्थेन रक्ते प्रत्ययाः भविष्यन्ति यदा शब्दस्य स तस्य अर्थस्य प्राप्तिर्नैव जायते शब्दे असंभवात् अर्थेन
रक्ते अर्थेन रक्ते तथा समुद्र भिन्न तत्र क्षमताम् शब्देन रक्ते प्रत्यय उत्पद्यन्ते शब्दे असंभवात् अर्थेन रक्ते प्रत्यय भवति तो शब्देन रक्ते प्रत्यय भवन्ति इत्युक्ते शब्दे तत्र रक्तस्य ज्ञानं कथं स्यात् तो शब्दे असंभवात् अर्थेन रक्ते प्रत्यय भविष्यन्ति इति कथनस्य आशयः भाष्यकारस्य एतद् विषयेपि अत्र कैयटः कथयत् द्वाभ्याम् इति प्रतीकमादाय सच द्विविधः वाच्य प्रवृत्ति निमित्त रूपः वाच्य प्रवृत्ति निमित्त रूपः अत्र कर्ण साधना घय प्रत्ययः वर्तते तत्र शुक्लस्य भावः शुक्लत्वं शुक्ल शब्दस्य गुणे वर्तमानस्य भावः अत्र गुण समवायी सामान्यं तस्माद्धि निमित्ता शुक्ल शब्दः स्वस्मिन् अर्थे गुण लक्षणं भवति अर्थात् गुणं कथयति द्रव्ये तु वर्तमानस्य शुक्ल शब्दस्य गुणः अत्र भावः भवति एङ्गो शब्दस्य द्रव्ये वर्तमानस्य जातिः भावः भवति राजपुरुष शब्दस्य यत्र सम्बन्धस्य प्रतीतिः भवति तत्र सम्बन्धः भावः भवति एवं रूपेण अत्र प्रतीतिः जायते स्वेन अर्थेन यत् अत्र उल्लिखितं सम्भवात् अत्र स्वेन अर्थेन इति अत्र यत् कथितं वर्तते सर्वे शब्दाः स्वेन अर्थेन भवन्ति स तेषाम् अर्थः इति भाष्यप्रतीकमादाय अत्र कैयटः कथयति स्वेन अर्थेन इति शब्दानां स्वार्थः वाच्यः तेन भवन्ति इति तत्र विग्रहः तेन विग्रहस्य किं तत्र स्वरूपं भवति अथवा कः अर्थः अत्र वयम् अग्रे तावत् उच्यते यत् कैयटः कथयति तत्र शुक्लस्य भावः शुक्लत्वं शुक्लशब्दस्य गुणे वर्तमानस्य भावः गुणसमवायी सामान्यं तस्माद्धि निमित्तात् शुक्लशब्दः स्वस्मिन् अर्थे गुणलक्षणं भवति अर्थात् प्रवर्तते इत्यर्थः द्रव्ये तु वर्तमानस्य शुक्लशब्दस्य तत्र गुणः भावः भवति यथा गो शब्दस्य द्रव्ये वर्तमानस्य जातिः भावः भवति राजपुरुष शब्दस्य सम्बन्धः इति बोध्यं तो स्वेन अर्थेन इति प्रतीकमादाय अत्र वदति शब्दानां स्वार्थः वाच्या तेन भवन्ति तत्र स्वार्थवाचकः कथ्यते अग्रे तावत् अत्र उच्यते यत् स्वेन अर्थेन इति विषये शब्दानां स्वार्थः वाच्यः तेन भवन्ति अर्थात् स्वार्थेन भवन्ति तत्र वाचकत्वेन प्रवर्तन्ते इत्यर्थः वाच्यः अर्थः शब्दभवने करणत्वेन विवक्षितः भवति अर्थप्रत्ययानां शब्दप्रयोगात् भवति अर्थस्य करणत्वम् स तेषाम् अर्थः तेषां शब्दानाम् अर्थः यत्तदो नित्याभिसम्बन्धात् यस्मात् इत्यपेक्षते एवं अत्र प्रतिपादनं जातम् अग्रे तावत् उच्यते नैव मन्यत्र इति नैव मन्यत्र भवति नहि तेन रक्तं रागात् इत्यत्र शब्देन रक्ते प्रत्ययः उत्पद्यन्ते इति यः भाष्यग्रन्थः तस्मिन् विषये अत्र कैयटः कथयति अन्यत्र शब्दार्थ संबंधी प्रत्ययार्थो निर्दिश्यते न तु शब्द संबंधी इत्यर्थः यतः सूत्रं वर्तते शब्दे असंभवात् शब्द संबंधित्वं प्रत्यार्थस्य तत्र शब्द संबंधित्वं प्रत्यार्थस्य नोपपद्यते कथं कषायादि शब्देन रागाद्य संभवात् ततः शब्दार्थ संबंधित्वं प्रत्यार्थस्य आधीयते इह तु न शब्दस्य तदर्थस्य इव अत्र उच्यते शब्दार्थ संबंधित्वं प्रत्यार्थस्य आश्रियते इह तु शब्दस्य तदर्थस्य इव भाव संबंध संभवात् तद्वाचिनी कामचारात् प्रकृतिः आश्रियते यथा हि शुक्लस्य द्रव्यस्य
गुणः भावः तद्वद तद्वशादपि एवं एवं अत्र शुक्लस्य भावः गुणः भावः भवति तद्वशादि शुक्लं द्रव्यं भवति एवं गोतसंभात गौरद्रव्यं भवति एवं शुक्लादि शब्दस्य द्रव्ये वर्तमानस्य तद्भावः गुणः भवति दाश्रयश्च तत्र तो एवं अत्र शुक्लादि शुक्ल शब्दस्यापि द्रव्ये वर्तमानस्य गुणः भावः भवति तद्वशात् तस्य द्रव्ये वर्तमानात् गोत्ववशाच्च गो सदृशस्य गो शब्दस्य इत्येवं सर्वं मात्रेयम् अन्यथा अत्र किं स्यात् तद्वशात् तस्य द्रव्ये वर्तमानात् गोत्ववशाच्च गो शब्दस्य इत्येवं सर्वत्र अवश्यं नाम निश्चेतव्यम् नानात्वं यौगपद्यम इत्यादौ पूर्वत्र लक्षणे नानाभूतार्थाभिधायिनः युगपद्भूतार्थाभिधायिनश्च द्रव्यधर्मे असद्भावे युगपद्भावे च प्रत्ययः भवति उत्तरत्र शब्दाभिधायिभ्यां तत्र गुणवचनाभ्यां पूर्वोक्तः एव भावे प्रत्ययः अर्थात् येऽपि गुणवाचिनः शब्दाः सन्ति किन्तु ते द्रव्यं कथयन्ति तदा तेषां भावः द्रव्यं भवति यदा ते गुणवाचिना एव स्युः तर्हि तेषाम् अपि अर्थः गुणः एव जायते तो एवं अत्र विचारः सञ्जातः अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।